संस्कृत समाराधकाः श्रोतारः नमस्कारः। संस्कृत साप्ताहिकी कार्यक्रमे अस्मिन् भवतां हार्दिकम् अभिनन्दनम्। इयमहं लता कार्यक्रमस्य उद्घोषिका। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। सर्वेऽपि वयं सुखमिच्छामः। सुखं कामयमानाः एव मानवाः जीवने नानाविधानि कर्माणि कुर्वन्ति। आयान्तु तावत् कार्यक्रमस्य आरम्भः अद्य सुखसन्दर्भख्यापकेन सुभाषितेनैव कुर्मः। कर्णप्रियं सुभाषितं गायति दिव्यानन्द झाः। सन्तोषामृततृप्तानां यत् सुखं शान्तिरेव च, न च तद्धनलुब्धानां इतश्चेतश्च धावताम्। संतोष के अमृत से तृप्त व्यक्तियों को जो सुख और शांति मिलती है, वह सुख शांति धन के पीछे इधर उधर भागने वालों को नहीं मिलती। अहो संतोषमेवास्ति परमं सुखम्। मित्राणि, साम्प्रतं प्रसंग प्रभागं प्रस्तौति मम सहयोगी नरेन्द्र दत्त सेमवालः। आपूर्यमाणम् अचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत्, तद्वत् कामायम् प्रविशन्ति सर्वे, स शान्तिमाप्नोति न कामकामी। विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः, निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यते, स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति। मित्राणि, इदानीं जगतः घटनाक्रमान् संस्कृतभाषायां श्रोष्यामः। गतसप्ताहे घटितान् घटनाक्रमान् संकलय्य उपस्थितोऽस्ति पुरुषोत्तम शर्मा। प्रधानमन्त्रिणा नरेन्द्रमोदिना केन्द्रं राज्यानि च यासचक्रवातेन प्रभावितक्षेत्रेषु सामान्यस्थितिं सुनिश्चेतुम् अध्यर्थितानि। प्रधानमन्त्री चक्रवात प्रभावस्य समीक्षायै ओडिशा पश्चिमबंगालयोः यात्राम् अकरोत्। वित्तमन्त्री निर्मला सीतारमण वर्यायाः अध्यक्षतायां वस्तुसेवाकर परिषदः उपवेशनं नवदिल्ल्याम् अभवत्। स्वास्थ्यमन्त्रालयेन उक्तं यत् भारते कोविड संक्रमितानां नूतन प्रकरणानि सम्प्रति अपचीयन्ते। आरोग्यप्राप्तवतां प्रतिशतता च अनवरतं वर्धते। विदेशमन्त्री डॉ एस जयशंकरः न्यूयॉर्क नगरे संयुक्तराष्ट्र महासचिवेन अंतोनियो गुतेरेस इत्यनेन सह अमिलत्। सूचना प्रौद्योगिकी मन्त्रालयेन उक्तं यत् सामाजिक सञ्चार माध्यमैः विवादं त्यक्त्वा भारतीय विधेः पालनं कर्तव्यम्। अपि च दुबई नगर्यां प्रवर्तमानायाम् एशिया महाद्वीपीय मुष्टामुष्टि प्रतियोगितायां भारतीय क्रीडकैः भद्रं प्रदर्शनं विधीयते। सुहृत् श्रोतारः, अग्रे सरामः ज्ञान विज्ञान प्रभागं प्रति। अत्र विभिन्नैः संस्कृत विद्वद्भिः सह साक्षात्कारः समाचर्यते। तर्हि अद्यतनम् इममेव साक्षात्कार विशिष्टं प्रक्रमं समादाय उपस्थितः अस्ति मम सहयोगी युवराज भट्टराई। नेपालदेशस्य प्राच्यविद्यामनीषी संस्कृत व्याकरण शास्त्र कोविदः गुरुकुल पद्धत्या संस्कृतस्य भाष्यमाण स्वरूपस्य प्रतिष्ठापनार्थं प्रयत्नपरः आचार्यः गुरुप्रसाद सुवेदी वर्यः विश्वस्य संस्कृत वाङ्मय सेवकेषु अन्यतमो वर्तते। असौ नेपालदेशे गुरुकुलस्य प्रवर्तकः सञ्चालकश्च वर्तते। आचार्यवर आकाशवाणी पक्षतः भवते हार्दिकम् अभिनन्दनं व्याहरामि। भवते युवकवये युवराजाय अभिनन्दनार्थं धन्यवादाः। आचार्यवर, भवान् नेपाल राष्ट्रे संस्कृतस्य विकासाय प्रयतमानः अस्ति। नेपालदेशे अद्यत्वे संस्कृतस्य स्थितिः कीदृशी अस्ति? सर्वकार पक्षतः जनपक्षतश्च कीदृशाः प्रयासाः विहिताः सन्ति? सम्यक् उक्तवान् भवान्। नेपालदेशे संस्कृतस्य स्थितिः महनीया अस्ति। प्राचीना परम्परा नेपालदेशस्य संस्कृतमयी आसीत्। नेपालदेशः देवदेशः इति उच्यते।
अत्र बहवः मुनयः तपश्चक्रु तपोभूमि साधनाभूमि इयम् अस्ति। भगवतः पशुपतिनाथस्य देशः, भगवत्या गुह्यकाल्याः देशः। पशुपतिनाथ संरक्षिते अस्मिन् देशे प्राचीनकाले या संस्कृतविद्वत् परम्परा आसीत् तस्या संरक्षणार्थम् अस्माभिः प्रयासः करणीयः। साम्प्रतं सर्वकारपक्षतः अपि संस्कृतस्य संरक्षणार्थं प्रयासाः विधीयन्ते। तदपेक्षया जनपक्षतः अधिकाः प्रयासाः अपि विधीयन्ते। यथा इदानीं संस्कृत सम्भाषण प्रयासः जने जने संस्कृतं स्यात् एतदर्थं संस्कृत सम्भाषण शिबिराणि सञ्चाल्यन्ते। एवञ्च जनानाम् अपि संस्कृते अभिरुचि प्रतिदिनम् एधमाना अस्ति। जनाः संस्कृतस्य ज्ञानं कथं स्यात् इति एतस्मिन् विषये इदानीम् उत्सुकाः दृश्यन्ते। एवञ्च जनाः विविधान् कार्यक्रमान् समायोज्य संस्कृतमयः नेपालः स्यात् एतदर्थं प्रयतमानाः सन्ति। महोदय, इदं श्रूयते यत् तत्र नेपालदेशे गुरुकुलानाम् उत्थानं वर्धमानमस्ति। बहूनां गुरुकुलानां वृद्धिर्दृश्यते। संस्कृत विद्वत् परम्परा नेपाले पुनः कदा पर्यन्तं जनमानसे पूर्ववत् प्रतिष्ठाम् आप्स्यते इति विषये किमस्ति भवतः मन्तव्यम्? उत्तमः प्रश्नः पृष्टः भवता। नेपालदेशे गुरुकुलानां संख्या वर्धमाना इव दृश्यते। यद्यपि गुरुकुलानि नवीनानि स्थापितानि न, प्राचीनानि एव गुरुकुलानि इदानीं पुनरुत्थापितानि सन्ति। प्राचीनकाले गृहे गृहे गुरुकुलमासीत्। नेपालदेशस्य बहुषु ग्रामेषु इदानीमपि सा परम्परा कथञ्चित् सुरक्षिता अस्ति। ज्योतिषविद्याया परम्परा, यथा आयुर्वेदस्य परम्परा, यथा तन्त्रविद्याया परम्परा, पौरोहित्यविद्याया परम्परा, एवञ्च कतिपय विषयाः ग्रामे ग्रामे गृहे गृहे सुरक्षिता परम्परा अस्ति। तां परम्परां, लुप्तप्रायां परम्परां पुनरुद्बोधयितुं, पुनर्जागरयितुम् इदानीम् अस्माकं प्रयासः अस्ति। वयं विश्वसीमः यत् या नेपाले प्राचीना संस्कृतविद्वत् परम्परा आसीत् सा परम्परा पुनः जनमानसे पूर्ववत् प्रतिष्ठास्यते इति एतदर्थम् अस्माभिः प्रयासः करणीयः अस्ति। प्राचीनकाले या परम्परा आसीत् मध्ये विच्छिन्ना परम्परा, इदानीं विद्याया अध्ययनार्थं, पौरस्य दर्शनानाम् अध्ययनार्थं नेपालदेशे व्यवस्था अस्ति। बहुषु स्थानेषु अत्रत्या महात्मानः, अत्रत्याः विद्वांसः गुरुकुलानि प्रवर्तयन्ति, गुरुकुलानि सञ्चालयन्ति। तत्र अधीयानाः छात्राः संस्कृतशास्त्रार्थ परम्पराम् इदानीम् अपि प्रवर्तयन्ते। अतः वयं विश्वसीमः यत् प्राचीन परम्परा या आसीत् सा पुनरपि प्रतिष्ठिता भविष्यति। मान्य महोदय, इदम् आमन्यते यत् संस्कृताध्ययने केवलं रटनमेव भवति। संस्कृत शिक्षकत्वेन अस्मिन् विषये भवतः किमपि मतं कृपया उच्यताम्। सत्यमुक्तं भवता। संस्कृताध्ययने केवलं रटनमेव भवति, तत्र बोधः न भवति इति लाञ्छना अस्ति। तत्र अस्माभिः द्विधा एतत् द्रष्टव्यं भवति। संस्कृताध्ययने केचन विषयाः रटनीया अपि भवन्ति। यथा संस्कृताध्ययनस्य सोपानानि 4 सन्ति। अधीति, बोध, अध्ययनं, प्रचारश्चेति। अधीतिकाले रटनमपि अपेक्षितं भवति। यथा पाणिनीय अष्टाध्याय्याः सूत्राणि रटनं विना कण्ठगतानि न भवन्ति। तेन विना शास्त्रपरम्पराया रक्षा न भवति। अतः रटनमपि अपेक्षितं। परन्तु रटनमेव इति असत्यम्। संस्कृते प्रायः बोधः भवति, बोधात्मकः एव व्यवस्था भवति। यतोहि वयं गुरुकुले पाठयाम, संस्कृतविद्यालये महाविद्यालये च पाठयाम। तत्र छात्राः यदा बोधपूर्वकं पाठिताः भवन्ति तदा सपदि विषयस्य उपस्थापनं भवति। संस्कृतपरम्परा तु तादृशी अस्ति यत् उदाहरणमुखेन, आगमनविधिमुखेन संस्कृतस्य अध्ययनम् अध्यापनं भवति। साम्प्रतिक गुरुकुलेषु, साम्प्रतिक संस्कृतविद्यालयेषु, महाविद्यालयेषु च संस्कृतस्य बोधपूर्विका शिक्षा अस्माभिः प्रवर्तनीया अस्ति। सा इदानीं प्रवर्तते च। सुवेदी महोदय, भवान् संस्कृत गुरुकुलं सञ्चालयति, तत्र अध्यापयति च। अहं ज्ञातुमिच्छामि यत् संस्कृत गुरुकुलेषु सामान्य पाठशालासु च का भिन्नता भवता विभाव्यते? संस्कृत गुरुकुलं नाम गुरोः कुलम्। गुरुकुले गुरवः भवन्ति, एवं च शिष्याः भवन्ति। शिष्याः गुरुम् अनुसृत्य सदाचारस्य, चरित्रस्य विकासं कुर्वन्ति, एवं अन्तर्निहित चेतनाया विकासं कुर्वन्ति, आध्यात्मिक ज्ञानार्जनं कुर्वन्ति।
आध्यात्मिक ज्ञानस्य पुनरुद्बोधनं कुर्वन्ति। सा विद्या या विमुक्तये इति विद्याया या मर्यादा अस्ति, या परम्परा अस्ति, ताम् अवगच्छन्ति। संस्कृत विद्या केवलं जीविकार्थं न, संस्कृत विद्या तु विमुक्त्यर्थं न तु भोक्त्यर्थम् इति गुरुकुले पाठ्यते, गुरुकुले बोधः भवति। सामान्य पाठशालासु सा गुरुशिष्य परम्परा न दृश्यते। सामान्य पाठशालासु गुरुः शिक्षकरूपेण वेतनभागरूपेण आगच्छति। शिष्याश्च केवलं विद्यार्थिनः सन्तः आगच्छन्ति, न शिष्यभावनया आगच्छन्ति। अतः सामान्य पाठशालासु अधीयानः छात्राः प्रमाणपत्रं सम्प्राप्य कृतकृत्याः भवन्ति। गुरुकुले स्थिताः छात्राः प्रमाणपत्रस्य महत्त्वं न अवगच्छन्ति। ते तु केवलं बोधस्य, केवलं चरित्रस्य, केवलं अन्तर्निहितचेतनाया, केवलं कर्तव्यस्य बोधम् अवगच्छन्ति। एतदर्थं संस्कृत गुरुकुल परम्परा या अस्ति सा मूलतः नेपालस्य प्राचीन विद्या परम्परा अस्ति। तां विद्या परम्परां पुनः उद्बोधयितुं पुनर् अवगन्तुं गुरुकुलानां भूमिका महती अस्ति इति अहं विभावयामि। सुवेदिवर्य, अन्ते अहं जिज्ञासामि यत् नेपालदेशे सर्वकारपक्षतः संस्कृत संवर्धन दृशा किं विधीयमानमस्ति, किं च संस्कृताय भवद्भिः अपेक्ष्यते, कृपया श्रोतृजनेभ्यः प्रतिपाद्यताम्। नेपालदेशे प्रत्यक्षरूपेण प्रशासनद्वारा तादृशाः कार्यक्रमाः समायोजिताः तु न दृश्यन्ते, परन्तु विश्वविद्यालयपक्षतः कदाचित् कार्यक्रमाः आयोज्यन्ते। तदपेक्षया साधुभिः महात्मभिः सञ्चालितेषु गुरुकुलेषु संस्कृत संवर्धनार्थं राष्ट्रियस्तरीय प्रतिस्पर्धाः समायोज्यन्ते। एतदर्थं पुरस्कार व्यवस्था, सम्मान धनराशि व्यवस्था अपि विधीयते। अस्माभिः साकं सम्भाषणाय भवते आकाशवाणी पक्षतः भूरि भूरि धन्यवादाः। भवते आकाशवाण्यै श्रोतृजनेभ्यश्च मम पक्षतः अपि सहस्रशः धन्यवादाः। नमो नमः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। प्रियाः श्रोतारः, अग्रिमे संस्कृत दिग्दर्शन क्रमे मम सहयोगी सुनील जोशी प्रस्तौति अधिविश्वं संस्कृत प्रचाराय संरक्षणाय च प्रवर्तमानं गतिविधि सन्दर्भख्यापकम् इदं वृत्तविशेषम्। बुद्ध पूर्णिमायाः अवसरे इंटरनेशनल बुद्धिस्ट कॉन्फेडरेशन द्वारा आयोजिते वैशाख वैश्विक समारोहे प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् मानव सेवा प्रेम च भगवतः बुद्धस्य प्रमुखः सन्देशः आसीत्। कार्यक्रमे अस्मिन् भारतं प्रतिनिदधति कैटलॉग ऑफ मंगोल तंजूर इति ग्रन्थस्य सम्पादिका डॉ शशिबाला निगदितवती यत् अस्मिन् ग्रन्थे प्रायः 3,000 संस्कृत भाषातः मंगोलियाई भाषायाम् अनूदित ग्रन्थाः प्राप्यन्ते। साहित्य शास्त्र मूर्धन्यो विद्वान् काशी वास्तव्यः आचार्यः रेवा प्रसाद द्विवेदी वर्यः दीर्घकालिक रोगानन्तरं दिवंगतः। प्रधानमन्त्री गृहमन्त्री अमित शाहः, उत्तर प्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः, काशी विद्वत् परिषदः अध्यक्षः प्रोफेसर रामयत्न शुक्लश्च अस्मै विदुषे श्रद्धाञ्जलिं प्रदत्तवन्तः। संस्कृत बल्गारिया इति शब्दकोशस्य निर्माता प्रोफेसर रामकृष्ण कौशिकः अपि दिवंगतः। प्रोफेसर रामकृष्ण कौशिकः एकः प्रतिष्ठितः प्राच्य विद्या कोविदः आसीत्। अनेन बल्गारिया विश्वविद्यालये भारतीय दर्शन संस्कृतिः हिन्दी भाषायाश्च प्रशिक्षणं कारितम्। मित्राणि, सम्प्रति बालमनोवल्लरी भागः प्रस्तोष्यते। अत्र प्रभागे अद्य एकां प्रेरणाप्रदां संस्कृतकथां श्रावयति दिल्ल्याः द्वारका स्थितस्य बालभारती पब्लिक विद्यालयस्य छात्रा काव्या। अस्य शीर्षकम् अस्ति वणिक्सेवकयोः कथा। वर्तमाननगरे एकः कुशलः आपणिकः आसीत्। एकदा सः निजकन्यायाः विवाहम् उपलक्ष्य भोजनस्य आयोजनम् अकरोत्। तस्मिन् आयोजने तस्य राज्यस्य नृपः प्रजाजनाः च आमन्त्रिताः आसन्। आपणिकः सर्वेषां बहुमानम् अकरोत्।
कश्चन सेवकः तत्र आसन्दिकायाम् उपविशति। क्रुद्धः आपणिकः तं बहिः निष्कासितवान्। अनेन व्यवहारेण सेवकः लज्जितः भवति। सः एतस्य प्रतिकारं कर्तुम् इच्छति। एकदा सेवकः नृपस्य कक्षे सम्मार्जन कार्यं करोति स्म। नृपम् अर्धनिद्रायां ज्ञात्वा सः अवदत् एतस्य आपणिकस्य ईदृशं दुस्साहसं यत् राज्ञा सह दुर्व्यवहारं करोति। सेवकस्य वार्तां श्रुत्वा नृपः सशङ्कितः जातः। सः राजसभायाम् आपणिकस्य आवागमनं निषिद्धम् अकरोत्। अग्रिमदिने आपणिकस्य आगमने प्रहरेण तम् अन्तर्गमनात् निवारयन्ति। तत्रोपस्थित सेवकः एतत् सर्वं दृष्ट्वा तस्य उपहासं करोति। आपणिकः अधुना सर्वं वृत्तम् अवगच्छति। एकदा आपणिकः तं सेवकं निजगृहम् आहूय तस्य बहुसेवा सत्कारम् अकरोत्। उपहारं दत्त्वा तं क्षमायाचनं करोति। सेवकः प्रसन्नो भूत्वा तं तस्य सम्मानं पुनः प्रापयितुं कथयति। अग्रिमदिने पुनः नृपम् अर्धनिद्रायां मत्वा सः बुद्बुदं करोति। हे भगवन्, अस्माकं मूर्खं नृपः स्नानागारे कर्कटीं खादति। इति श्रुत्वा नृपः क्रुद्धः भवति। सेवकः अपि क्षमायाचनं करोति। नृपः अचिन्तयत् यदि एषः सेवकः मम विषये एवं कथयति तर्हि अवश्यमेव एव तस्य आपणिकस्य विषये अपि अनुचितम् एव कथयति स्म। अग्रिमदिने नृपः आपणिकम् आहूय तस्य सम्मानं करोति। मित्राणि, साम्प्रतं संस्कृत, हिन्दी, मराठी इति भाषात्रये पञ्चवाक्यानि अस्मान् शिक्षयति मुदिता वेतालः। अयमस्ति एकं भारतं श्रेष्ठं भारतम् इत्याख्यः प्रभागः। प्रथमं वाक्यमस्ति भारतं विश्वस्य बृहत्तमं लोकतन्त्रमस्ति। पहला वाक्य है भारत विश्व का सबसे बड़ा लोकतंत्र है। मराठी में भारत विश्वातलं सर्वात मोठं गणतंत्र आहे। द्वितीयं वाक्यमस्ति विधायिका, कार्यपालिका, न्यायपालिका च लोकतंत्रस्य अंगानि सन्ति। दूसरा वाक्य है विधायिका, कार्यपालिका और न्यायपालिका लोकतंत्र के अंग हैं। मराठी में विधायिका, कार्यपालिका आणि न्यायपालिका हे लोकतंत्राचे अंग आहेत। तृतीयं वाक्यमस्ति विधायिका विधेः निर्माणं करोति। तीसरा वाक्य है विधायिका कानून का निर्माण करती है। मराठी में विधायिका कायद्यांचा निर्माण करते। चतुर्थं वाक्यमस्ति कार्यपालिका विधेः अनुपालनं कारयति। चौथा वाक्य है कार्यपालिका कानून का पालन करवाती है। मराठी में कार्यपालिका जनतेकडून कायद्यांचे पालन करवून घेते। पंचमं वाक्यमस्ति न्यायपालिका समान न्याय व्यवस्थां प्रवर्तयति। पांचवा वाक्य है न्यायपालिका समान न्याय व्यवस्था को लागू करती है। मराठी में न्यायपालिका सर्वांसाठी सारखी न्याय व्यवस्था करते। धन्यवादाः। मान्याः, अग्रे सरामः आन्वीक्षिकी प्रक्रमं प्रति। मे मासस्य 25 दिनाङ्कः क्रान्तिकारी रामबिहारी बोसस्य जन्मदिवसत्वेन प्रसिद्धः अस्ति। अपि च मे मासस्य 27 तिथौ भारतस्य प्रथम प्रधानमन्त्रिणः पण्डित जवाहरलाल नेहरू वर्यस्य पुण्यतिथिः भवति। श्रोतारः, सम्प्रति समागतः कार्यक्रमस्य समापनकालः। अस्य संस्कृत साप्ताहिकी कार्यक्रमस्य विषये प्रतिक्रिया प्रेषण कामानां कृते ईमेल संकेतोऽस्ति संस्कृत साप्ताहिकी SANSKRITSAPTAAHIKEE@gmail.com। साम्प्रतं समापनं समुद्घोषयामः। आगामि सप्ताहे पुनरागमिष्यामः। तावत् गृहस्थाः भवन्तु, स्वस्थतां समाचरन्तु। नमो नमः। प्रस्तुत है संस्कृति संदेश।